श्रीगुरुभ्यो नमः। हरिः ॐ। दृष्टिरस्यावाग्ने अग्निमामादञ्जाहि निक्रव्यादक् सेधा देवायाजं वाह ध्रुवमासि पृथिवीन्द्रग् ब्रह्मवानित्वा क्षत्रावाणी साजा तावन्योपादाधामि भ्रातृव्यसि यव्वाधाय अग्ने ब्रह्मागृभणीख्वाधारुणामसि यन्तारिक्षन्द्रिक् ह ब्रह्मावानित्वा क्षत्रावाणी सा जातावन्योपादाधा बिभ्रातृव्यसि यव्वाधाय धर्त्रामासीदीमन्द्रिक् ह ब्रह्मावानित्वा क्षत्रावाणी सा जातावन्योपादाधा बिभ्रातृव्यसि यव्वाधाय विश्वाभ्यस्त्वाशाभ्य उपादाधामि चेतस्थोर्ध्वाचेतो भृगूणामङ्गिरासान्तावासातपि यध्वं मा।